ओम विश्वं विश्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभूतभावो भूतात्मा भूतभावनः भूतात्मा भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहोपश्रीमान् एकेशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिनिधिरव्ययः शम्भो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभुश्चर्मुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्तष्ट्वा सविष्ठस्थविरो ध्रुवः अग्राह्यस्काश्वतस्कृष्णो लोहिताक्षप्रतर्दनः प्रवृतक्तिक्सुधाम पवित्रं मङ्गलं परम् ईशान प्राणदो प्राणो देष्टश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञस्कृतिरात्मवान् सुरेश शर्म शर्म विश्वरेता प्रजाभवः अहत्संवर्तको व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुमना सत्य समात्मा संमितः समः अमोघ कुंडरीकाक्षो ऋषकर्मा ऋषाकृतिः रुद्रो भोशिरा भद्रुर्विश्वयो निःशुचिश्रवाः अमृत शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्स्थेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षस्तुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्टश्चतुर्भुजः भाजिष्णुर्भोजनं भोक्ता संयुष्णुर्गददाजिदः अनघो विजयो जेता विश्वयो निपुनर्वसुः उपेन्द्रो वामनस्प्रांशुरमोघ सुश्रुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महात्साओ महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्वेश्य वपुस्त्रीमानमे आत्मा महादिदृक् महेश्वासो मयि वर्ता श्रीनिवास सतांगतिः अनिरुद्धोऽसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो सुपर्णो भुजगोत्तमः हिरण्यनाभसतपा पद्मनाभ प्रजापतिः अमृत सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मरश्चास्ता विश्रुतात्मा सुरारिः गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषस्त्रग्विवाचस्पतिरुदारधिः अग्रनिर्ग्रामनिर्श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः आवर्तनो निरुक्तात्मा संवृतः संप्रमर्दनः महत्संवर्तको अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुक् विभुः तत्कर्ता सत्कुतः नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकुशुचिः सिद्धार्थ सिद्ध संकल्प सिद्धि साधनः ऋषाहि ऋषभो विष्णु ऋषपर्वा ऋषोदरः वर्धनो वर्धमानस्य विक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपस्थितिविष्टप्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः
रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दुस्फुरेश्वरः औषधं जगतस्ते तु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृत्कन्तः कामप्रद प्रभुः युगादियुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टशिखण्डी नौशोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतित प्राणदो वासवानुजः अपाननिधिरधिष्ठानम् अप्रणत प्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहत् भानुरादिदेव पुरन्दरः अशोकस्तारनस्तारशूरशौरिर्जनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरवृत् मशिरुद्धोरुद्धात्मा महाक्षो गुरुडध्वजः अतुलशरभो भीमत्समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान्तमितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवानमिताशनः उद्भव शोभनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गणो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवा परर्धि परमस्पष्टस्तुष्ट पुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः काल परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः समीहनः यज्ञयुज्यो महज्जच्च क्रतुस्तत्रं सताङ्गतिः सर्वदर्शि विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवितः सुखोजत्सुखदः मनोहरोजित क्रोधो वीरबाहुर्विनो विदारणः स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्तिरत्नगर्भोदनेश्वरः धर्मकुद्धर्मी सरसक्षरमक्षरम् अविज्ञाता सहस्रांशूर्विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतबुद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः पुरुषत्तमः विनयो जय सत्यसंघो दाशारस्तात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः
त्रिविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयन्तकः अजो महार्हस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द कुशेन कनकाङ्गदि गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः महावेदासाङ्गोजित कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो रुक्ष पुष्कराक्षो मामनाः भगवान् नन्दी हलायुधः आदित्यो ज्योतिरादित्यस्तैर्गतिसत्तमः सुरन्वाखण्ड परशुर्दारुणो द्रविणप्रदः विस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगस्ताम निर्वाणं भेषजं भिषक् सन्न्यासकुचमशान्तो निष्ठा शान्तिपरायणम् शुभांग शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकुशिवः श्रीवत्सवक्षा श्रीवास श्रीपतिश्रीमतांवरः श्रीदश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरत्रेय श्रीमाल्लोकत्रयाश्रयः स्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतः चक्षुरनिश्शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुदात्मा विशोदनः अनिरुद्धो प्रतिरथत् पद्मिन्नो मितविक्रमः कालनेमिनियावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिहा हरि कामदेव कामकालः कामीकान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महावि स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारण प्रियः पूर्ण पुरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनावि सद्गति सत्कृति सद्दा सद्भुति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्तु यामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः सुवर्णवर्णो हेमाङ्गो वराङ्गत्
काही चुकून पुढे गेलो मी. एकोण एकच राहिलाय. एकोनैकस्तव किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरः विषमशून्यो दूतासीरचलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजो धन्यः सत्यमेधादरादरः तेजोरुषोदितिधरः सर्वशस्त्रवृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकतारंगस्तु तंतु वर्धना इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमा उद्भव सुंदर सुंदो रत्ननाभसुलोचनः नर्को वाजशन शृंगी जयंत सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधि कुमुद कुंदर कुंद पर्जन्य पावनो नीलः अमृतांशो मृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुरतस्सिद्धशत्रुजित् शत्रुतापनः न्यग्रोधो दुम्बरोश्वस्तश्चानुरान्ध्रनिषूदनः सरसास्ति सप्तजिह्वः सप्तेधा सप्तवाहनः अमूर्तिनगोचिन्त्यो भयकृत् भयनाशनः अनुर्वस्कृतस्थूलो गुणनिर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारकृत्कथितो योगी योगी सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवानः धनुर्धनो धनुर्वेदो दंडो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाहोरः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचित् हुतभुग् विभुः रवि विरोचन सूर्य सविता रविलोचनः अनन्तौतबुद्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमतबुधः सनातनतम कपिल कपिल व्ययः स्वस्ति स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोन्द्रकुण्डली चक्री विक्रमूर्जित शासनः शब्दतिगस्तब्दसः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमनाम्वरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरारक्षण संतो जीवन पर्यवस्थितः अनन्तरूपोऽनन्त श्रीर्जितमन्युर्भयापहः चतुरस्रो कबीरात्मा विदिशो व्यादिशो दिश अनादिर्भुर्भो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः
आधार निलयो धाता पुष्पा सप्रजागर उद्वग सत्पथाचार प्राणद प्रणव प्रण प्रमाणं प्राणनिलय प्राणपुत्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहना यज्ञकृद्यज्ञ यज्ञभृद्यज्ञ साधना यज्ञान्तकृद्यज्ञगृह्यं मन्नमन्नाद एव च आत्मयोनिस्तयं जातो वैखानस्तामगायनः देवकी नन्दनस्रष्टा क्षितिशः पापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वागदाधरः रताङ्गपाणिरक्षोभ्यस्त सर्वप्रयणायुधः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वागदाधरः रताङ्गपाणिरक्षोभ्यस्त सर्वप्रहरणायुधः सर्वप्रयणायुध ओम नमः इति। राधे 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 ताई घ्या. चालू करू ना. हो सुरू करा. ओम विश्वं विष्णुवषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषस्साक्षी क्षेत्रज्ञो क्षर एव च योगो योगविदान्येता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुर्तादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता धाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा सविरोध्वः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशान्न प्राणदः प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिःसृतः वसुर्वसुमना सत्य समात्मा समितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृत शाश्वत स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद् भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः स्मृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रंष्टश्चतुर्भुजः भ्राजेष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः
अतीन्द्रियो महामायो मुहुस्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देश्ववपुः श्रीमान् अमेयात्मा महाद्रिदृक् महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपाः पद्मनाभः प्रजापतिः अमृत्यु सर्वत्र सिंहः सन्धाता सन्धिमान् स्थिरः अजो दूर्मशनशास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारतिः अग्रणी ग्रामणीर्श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाक् आवर्तनो निवृत्त आत्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत् सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोदुतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्वितिः अमृतंशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित्नन्तजित् इष्टो विशिष्टशिष्टेश शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरी जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरम् महरदीरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भव क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभे क्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः
वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः ऋतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्ठो भूर्धर्मयूगो महामखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञयुज्यो महेज्यश्च ऋतुस्तत्रं सतां गतिः सर्वदर्शि विमुखात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरजितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृत्पः सोमः पुरसोत्तमः विनयो जयः सत्यसन्धो दाशार्हस्तात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा मुहोदतिशयोऽनन्तकः अजो महारहस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्कृत महावराह गोविन्दः सुशेषं कनकाङ्गदि गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्जितो कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली फलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणोद्रविणप्रदः दिवि स्पृक् सर्वदृक्प्यासो वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणं भेषजं विशक् सन्न्यासकृतक्षमक्षान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमताम्बरः श्रीदश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः
अर्चिस्मान् अर्चितो अर्चिस्मान् चिल् अर्चिस्मान् चिल् अर्चिस्मा चितस्कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमी निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणः प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीथकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्बुति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकस्तवः कः किं तत्पद्मनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः वर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गी वीरः विषमशून्यो हिताक्षिश्चलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधु सुमेधा मेधजो धन्यस्तत्यमेधाधराधरः तेजो वृषोदुतिधरः सर्वशस्त्रधरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविद एकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरत्रिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः